ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात इत्युक्ते भवद्भिः सह मेलनार्थं कश्चन शुभावसरः, किञ्च यदा स्वीयैः कुटुम्बजनैः सह मिलामः तदा तन्मेलनम् अत्यन्तं सुखदं सन्तोषप्रदं च भवति। मन की बात माध्यमेन भवद्भिः सम्मिल्य अहम् एतदेव अनुभवामि। किञ्च अद्य तु अस्माकं सहयात्रायाः अयम् अष्टाधिकशततमः प्रसङ्गः वर्तते। अस्माकं परम्परायाम् अष्टाधिकशतस्य अङ्कस्य महत्त्वं, तदीयं पावित्र्यं, गभीरस्य अध्ययनस्य कश्चन विषयः वर्तते। मालायाम् अष्टोत्तरशतं मणकाः, अष्टोत्तरशतवारं जपः, अष्टोत्तरशतं दिव्यक्षेत्राणि, अष्टोत्तरशतं घण्टाः, अष्टोत्तरशतसम्बद्धः अयम् अङ्कः अत्यन्तम् आस्थया सह सम्बद्धः वर्तते। अतः मन की बात प्रसारणस्य अष्टोत्तरशततमः अङ्कः मम कृते अत्यन्तं विशिष्टः वर्तते। एतेषु अष्टोत्तरशतप्रसङ्गेषु वयं जनसहभागितायाः नैकानि उदाहरणानि दृष्टवन्तः, तेभ्यः प्रेरणां च प्राप्तवन्तः। सम्प्रति अस्य घट्टस्य प्राप्तेः अनन्तरम् अस्माभिः नूतनया ऊर्जस्वितया तीव्रगत्या संवर्धनाय च सङ्कल्पः कर्तव्यः। किञ्च एषः कियान् महान् सुखदः संयोगः वर्तते यत् श्वस्तन सूर्योदयः 24,200 प्रथमः सूर्योदयः भविष्यति। वयं 24,200 वर्षे प्रवेक्ष्यामः। भवद्भ्यः सर्वेभ्यः 24,200 वर्षस्य नैकाः शुभकामनाः। सखायः, मन की बात प्रसारणस्य अनेके श्रोतारः मह्यं पत्रं विलिख्य स्वीयाः स्मरणीयाः क्षणाः सहकृतवन्तः सन्ति। 40,000,000,000 भारतीयानां शक्तिरेषा अस्ति यत् वर्षेऽस्मिन् अस्माकं देशः अनेकाः विशिष्टाः उपलब्धीः प्राप्तवान्। अस्मिन् वर्षे नारीशक्तिवन्दनाधिनियमः पारितः, यस्य प्रतीक्षा वर्षेभ्यः आसीत्। अनेके जनाः पत्रं विलिख्य भारतस्य पञ्चम्यै महत्यै अर्थव्यवस्थायै प्रसन्नतां प्रकटितवन्तः। अनेके जनाः G20 शिखरसम्मेलनस्य साफल्यं स्मारितवन्तः। सखायः, अद्य भारतस्य प्रत्येकं क्षेत्रम् आत्मविश्वासयुतं वर्तते, किञ्च विकसितभारतस्य आत्मनिर्भरतायाः च भावनया सम्पूरितं वर्तते। 24,200 एषा भावना गतिश्च अनुरक्षणीया वर्तते। दीपावल्याः अवसरे महान् व्यवसायः प्रत्यपादयत् यत् प्रत्येकं भारतीयः स्थानीयमुखरता वोकल फॉर लोकल इति मन्त्राय महत्त्वं प्रयच्छन् वर्तते। सखायः, अद्यापि अनेके जना मह्यं तृतीयचन्द्रयानस्य साफल्यम् अधिकृत्य सन्देशान् सम्प्रेषयन्तः भवन्ति। मे विश्वासः वर्तते यत् मामिव भवानपि अस्मदीयान् वैज्ञानिकान्, विशिष्यतया महिला वैज्ञानिकाः च अधिकृत्य गर्वम् अनुभवन्तः स्युः। सखायः, यदा नाटु नाटु ऑस्कर पुरस्कारं प्राप्तवान् तदा सम्पूर्णदेशः आनन्दितः सञ्जातः। एलिफेंट विस्परर्स् इत्यस्य कृते सम्मानवार्ता यदा श्रुता तदा को वा प्रसन्नः न जातः। अनेन माध्यमेन विश्वं भारतस्य रचनात्मकतां दृष्टवत्, किञ्च अस्मदीयां पर्यावरणीय संलग्नताम् अवगतवन्तः। वर्षेऽस्मिन् क्रीडाक्षेत्रे व्यायामिनः अपि सुष्ठु प्रदर्शनं कृतवन्तः। एशिया सम्बद्ध क्रीडायाम् अस्मदीयाः क्रीडकाः 7,100, एशिया पैरा सम्बद्ध क्रीडायां च 1,100 पदकानि सम्प्राप्तवन्तः। क्रिकेट विश्व चषक स्पर्धायां क्रीडकाः स्वीयैः प्रदर्शनैः सर्वान् आह्लादितवन्तः। अंडर 19 T20 इति विश्व चषक स्पर्धायाम् अस्मदीयस्य महिला क्रिकेट गणस्य जयः अत्यन्तं प्रेरणाप्रदो वर्तते। अनेकासु क्रीडासु क्रीडकानां समोपलब्धयः देशस्य गौरवं संवर्धितवन्तः। इतः परं 24,200 वर्षे पेरिस ओलंपिक इत्यस्य आयोजनं भविष्यति। तदर्थं सम्पूर्णः देशः क्रीडकानाम् उत्साहं संवर्धयन् अस्ति। सखायः, यदापि वयं सम्मिल्य प्रयत्नं कृतवन्तः
अस्माकं देशस्य विकासयात्रायां सकारात्मकः परिणामः सञ्जातः। वयं स्वातन्त्र्यस्य अमृत महोत्सवः मम मृत्तिका मम देशः चेत्यादृशैः सफलैः अभियानैः अनुभूतवन्तः स्मः। एतेषु अभियानेषु कोटिशः जनानां सहभागितायाः वयं साक्षिणः स्मः। 70,000 अमृतसरोवराणां निर्माणमपि अस्मदीया सामूहिकी उपलब्धिः वर्तते। सखायः मम अयं विश्वासः वर्तते यत् यः देशः नवसर्जनाय महत्त्वं न कल्पयति तस्य विकासः अवरुद्धः भवति। भारतस्य नवसर्जनकेन्द्ररूपेण निर्मितिः एतदेव संसूचयति यत् वयं नैव कदापि स्थास्यामः। 15,200 वर्षे वैश्विक नवीनता सूचकाङ्के वयं 81तमे स्थाने आस्म। अद्य अस्माकं स्थानं 40तमं वर्तते। वर्षेऽस्मिन् भारते स्वाम्यस्य संख्या अधिका आसीत्, यस्मिंश्च प्रतिशतं 60 यावत् गृहगतनिधिः आसीत्। QS एशिया विश्वविद्यालय क्रमाङ्के अस्मिन् पर्याये अधिकसंख्यायां विश्वविद्यालयाः सम्मिलिताः अभवन्। यदि आसाम उपलब्धीनां सूची निर्माणं कुर्याम तर्हि तत् कदापि पूर्णं न भविष्यति। अयं तु केवलम् आभासः वर्तते। भारतस्य सामर्थ्यं कियत् प्रभावपूर्णं वर्तते इत्येतत् देशस्य एताभिः सफलताभिः समुपलब्धिभिश्च देशस्य जनैः अस्माभिः प्रेरणा अवाप्तव्या, गर्वः विधेयः, नवीनः सङ्कल्पश्च कर्तव्यः। पुनरपि एकवारं 24,200 कृते भवद्भ्यः सर्वेभ्यः शुभकामनाः प्रयच्छामि। मदीयाः कुटुम्बजनाः, अधुना भारतम् अधिकृत्य अस्माकं सर्वत्र या च आशा यश्च उत्साहः वर्तते तत्सम्बद्धा चर्चा कृता। इयमाशा अयं च उत्साहश्च समीचीनः वर्तते। यदा भारतं विकसितं भविष्यति तदा तज्जन्यः सर्वाधिकः लाभः युवभ्यः एव भविष्यति। परन्तु युवभ्यः अस्य अधिकः लाभः तदा प्राप्स्यते यदा ते सुयोग्याः स्युः। अद्यत्वे वयं पश्यामः यत् जीवनशैली सम्बद्धव्याधिविषये बहु चर्चा सञ्जायते। अयं विषयः अस्मभ्यं विशिष्यतया युवभ्यः अत्यन्तं चिन्ताजन्यः विषयः वर्तते। मन की बात इत्यस्मिन् पर्याये अहं योग्य भारत संदर्भे भवत्सु सर्वेषु निविष्टिं सम्प्रेषयितुम् आग्रहं कृतवान्। तस्मिन् संदर्भे भवन्तः सर्वे यादृशं प्रतिस्पन्दं प्रकटितवन्तः सः मयि सम्यक् उत्साहं सम्पूरितवान्। नमो ऐप् इत्यत्र महत्या संख्यया मह्यं नूतनोद्यमिनः अपि स्वीय परामर्शान् सम्प्रेषितवन्तः। तेऽपि स्वीयानाम् अपूर्वाणां प्रयत्नानां चर्चां कृतवन्तः सन्ति। सखायः भारतस्य प्रयासेन 23,200 एतद्वर्षम् इंटरनेशनल ईयर ऑफ मिलेट्स अर्थात् अन्ताराष्ट्रिय श्रीअन्न वर्षरूपेण आचरितम्। एतस्मिन् क्षेत्रे कार्यं कुर्वद्भिः नूतनोद्यमी समवायैः अनेके अवसराः प्राप्ताः। एतेषु लखनऊ नगरे आरब्धः किरोज फूड्स इत्येषः, प्रयागराजस्य ग्रांड मा मिलेट्स अथ च न्यूट्रास्यूटिकल रिच ऑर्गेनिक इंडिया इति अनेके च अन्ये उद्यमी समवायाः सम्मिलिताः सन्ति। एल्पिनो हेल्थ फूड्स, अर्बोरियल अथ च किरोज फूड इत्येतैः समवायैः सम्बद्धाः युवानः पौष्टिक भोजनस्य विकल्पान् आदाय नवाचारमपि कुर्वन्तः सन्ति। बेंगलुरु इत्यस्य अनबॉक्स हेल्थ इति समवायेन सम्बद्धैः युवभिः एतदपि सूचितं यत् कथं ते जनानां रुच्यनुसारम् आहारचयने तेषां सहायतां कुर्वन्ति। शारीरिक स्वास्थ्यम् अवलम्ब्य यथा लोकानां रुचिः वर्धमाना अस्ति तथैव एतेन क्षेत्रेण सम्बद्धानां प्रशिक्षकाणां मार्गदर्शकानां वा पृच्छा अपि वर्धमाना अस्ति। जोगो टेक्नोलॉजीज सदृशाः नूतनोद्यमी समवायाः इमाः अपेक्षाः पूर्णा कर्तुं सहायतां कुर्वन्ति। सखायः अद्यत्वे शारीरिक स्वास्थ्यस्य अथ क्षेमादि विषयाणां चर्चा बहुधा भवति, परम् अनेन एव सम्बद्धः प्रमुखः च विषयः अस्ति मानसिक स्वास्थ्यस्य। एतद् ज्ञात्वा मम अत्यन्तं प्रसन्नता अस्ति यत् मुम्बई महानगरस्य इन्फीहिल अथ च योर दोस्त प्रभृतयः उद्यमी समवायाः क्षेम मानसिक स्वास्थ्यादीनां संवर्धनाय परिष्काराय च कार्यं कुर्वन्तः सन्ति। एतावदेव न, अद्यत्वे एतत् सर्वं साधयितुम् आर्टिफिशियल् इंटेलिजेंस इति कृत्रिम प्रज्ञा प्रविधेः अपि प्रयोगः क्रियमाणः अस्ति। सखायः अहम् अत्र कतिपयानाम् एव उद्यमी समवायानां नामोल्लेखं कर्तुं शक्नोमि, यतः एषा नामसूचिः अतिदीर्घा वर्तते।
अहं भवतः सर्वान् प्रति आग्रहं करोमि यत् फिट इंडिया इत्यस्य स्वप्नपूरणाय स्वास्थ्यक्षेत्रीयाणां नवाचारयुतानां उद्यमिसमवायानां च विषये लिखित्वा माम् अवश्यं प्रेषयन्तः भवन्तु। तावदहं भवद्भिः सह प्रथितयशसां जनानां शारीरिक मानसिक स्वास्थ्य विषयकान् अनुभवान् अत्र उपस्थापयितुम् इच्छामि। एषः प्रथमः सन्देशः अस्ति सद्गुरोः जग्गी वासुदेववर्यस्य। एषः स्वास्थ्य विषये विशेषरूपेण मानसिक स्वास्थ्यम् अवलम्ब्य स्वीयविचारान् कथयति। मन की बात इत्यस्य एतस्मिन् अंके मानसिक स्वास्थ्य विषये कथनम् अस्माकं सौभाग्यम् अस्ति। अद्यतने विश्वे मानसिक स्वास्थ्यस्य आधारावबोधः अत्यन्तम् अपेक्षितः, पूर्वापेक्षया च अत्यन्तं प्रासंगिकः अस्ति। मनोरोगाः अथ स्वीय स्नायुतन्त्राणि वयं कथम् अवलोकयामः इत्यनयोः परस्परं साक्षात् सम्बन्धः भवति। यदा वयं क्रियाशीलाः, क्षोभमुक्ताः, स्वतन्त्राः च भवामः तदा अस्माकं स्नायुतन्त्रं निर्धारयिष्यति यद् वयम् आन्तरिकरूपेण कथं सुखानुभूतिम् अनुभवामः। शान्ति, स्नेहानन्द, पीडा, अवसाद, उत्तेजनादीनां सर्वेषां रासायनिकः, स्नायुतन्त्रीयः च आधारः वर्तते। फार्मेकोलॉजी इत्येषा विज्ञानशाखा वस्तुतः बाह्यलोकात् रसायनानि योजयित्वा शरीरस्य अन्तरा रासायनिकम् असन्तोलनं सम्यक् कर्तुं प्रयासं करोति। मानसिक रोगाणाम् उपचारः नियन्त्रणं च एवं प्रकारेण भवति, परं यदा कोऽपि जनः अतिविषमस्थितौ भवति तदा एव बाह्यलोकात् औषधरूपेण रसायनानां ग्रहणं शरीरे भवेत्। वस्तुतः आन्तरिकायै मानसिक स्वास्थ्य स्थित्यै कार्याचरणम् उत आत्मनः समतापूर्णाय रसायन विज्ञानाय कार्याचरणं शान्तेः, आनन्दस्य तादृशं रसायन विज्ञानं चास्ति येन प्रत्येकं जनस्य जीवने कस्यचित् समाजस्य, विश्वस्य बहूनां राष्ट्राणां किं वा समग्र मानवतायाः सांस्कृतिकं जीवनम् अन्तर्निहितं भवेत्। एतदर्थं यौगिक प्रणाल्यां प्रक्रियाणां भिन्नस्तराः सन्ति ये पूर्णरूपेण प्रक्रियाणाम् आभ्यन्तरीकरणं कुर्वन्ति। जनाः सामान्य प्रक्रियाः कृत्वा ताभिः सह स्वजीवनसम्बद्ध रसायनविज्ञाने समतां, स्वस्नायुतन्त्रे च शान्तिमपि आनेतुं शक्नुवन्ति। अन्तःकल्याणपराः प्रविधयः ते सन्ति यान् वयं यौगिकविज्ञानं कथयामः। आयान्तु एतान् आचरेम। सामान्य रूपेण सद्गुरुः एवं प्रकारकैः विविध प्रकारैः स्वविषयम् उपस्थापयितुम् अभिज्ञायते। आयान्तु अधुना वयं प्रसिद्धां क्रिकेट क्रीडिकां हरमनप्रीत कौर महोदयां शृणुमः। नमस्कारः। अहं स्वदेशवासिनः मन की बात कार्यक्रम माध्यमेन किञ्चित् कथयितुम् इच्छामि। माननीय प्रधानमन्त्रिणा श्री नरेन्द्र मोदिनः फिट इंडिया इति पदक्षेपः प्रथमतया स्वकीय स्वास्थ्य मंत्रान् भवद्भिः सर्वैः सह वक्तुं मां प्रोत्साहितवान्। भवतः सर्वान् प्रति वन कैन नॉट आउट ट्रेन ए बैड डाइट इत्येषः अस्ति मम प्रथमः परामर्शः। एतस्य अर्थः अस्ति अस्माभिः अवधातव्यं यद् वयं कदा भोजनं कुर्मः, किं च खादामः इति। अधुनैव माननीयः प्रधानमन्त्री मोदीवर्यः बाजरा इति खाद्यान्नं भोक्तुं सर्वान् प्रेरितवान्। एतत् रोगप्रतिरोधक क्षमतां वर्धयति, स्थिरतया कृषिकार्ये सहायतां करोति, अथ च पाचने अपि सरलं भवति। नित्यं व्यायामः, सप्तहोरात्मिका च निद्रा शरीराय अत्यन्तम् आवश्यकी अस्ति। सुदृढतायै च सहयोगिनी भवति निद्रा। एतदर्थम् अनुशासनं, सातत्यं च अपेक्षितं भवेत्। यदा च भवन्तः परिणामम् अनुभविष्यन्ति तदा भवन्तः प्रतिदिनं स्वयमेव व्यायामं करिष्यन्ति। भवद्भिः सर्वैः सह संवादं कर्तुम् अथ स्वकीय स्वास्थ्य मंत्रस्य कथनाय अवसरप्रदात्रे माननीय प्रधानमन्त्रिणे बहुशः धन्यवादाः। प्रतिभाशालिन्या क्रीडिकायाः हरमनप्रीत महोदयायाः कथनं निश्चितरूपेण भवतः सर्वान् प्रेरयेत्। आयान्तु ग्रैंड मास्टर विश्वनाथन आनन्दवर्यं शृणुमः। वयं सर्वे जानीमः यत् तदीयायै शतरंज इति चतुरंग क्रीडायै मानसिक स्वास्थ्यं कियत् महत्वपूर्णं भवति। नमस्ते, अहं विश्वनाथन आनन्दः अस्मि। भवन्तः मां चतुरंग क्रीडा खेलने दृष्टवन्तः। अनेकवारं जनाः मां पृच्छन्ति यत् भवतः सुस्वास्थ्यस्य का नाम प्रक्रिया अस्ति। चतुरंग क्रीडातितराम् अवधानं, धैर्यं च अपेक्षते। अतः अहम् अनुसारि कार्यं करोमि यद्धि मां स्वस्थं, शक्तियुतं च धारयति। अहं प्रतिसप्ताहं 2 वारं योगाभ्यासं करोमि।
कार्डियो इति व्यायामं प्रतिसप्ताहं 2 वारं करोमि। अपि च शरीरस्य आनम्यतायाः आकुञ्चनस्य भारोत्तोलनस्य च विषये प्रतिसप्ताहं 2 वारं अवधानं ददामि। अपि च प्रतिसप्ताहं एकदिवसार्थं विश्रामं च करोमि। एतत् सर्वमपि चतुरङ्गक्रीडायाः कृते परमावश्यकम्। अतितरां मानसिक प्रयत्नार्थं 6-7 होरापर्यन्तम् अस्याः क्रीडायाः कृते शक्तिः आवश्यकी अस्ति। सहजतया चोपवेशनार्थं शरीरस्य आनम्यता अपि अपेक्षते। तथा च चतुरङ्गक्रीडायां काञ्चित् विशिष्टां समस्यां समाधातुं श्वासप्रश्वासयोः नियन्त्रणमपि सुतराम् अपेक्षते। मन की बात श्रोतॄणां कृते सुस्वास्थ्य विषयिणी मदीया युक्तिः इयमेवास्ति यत् शान्त मनसा स्वीकृत कार्यम् अनुष्ठेयम्। सुस्वास्थ्य विषयिणी सर्वोत्कृष्टा मदीया युक्तिस्तु इयमेव यत् अस्माभिः रात्रौ सौख्येन शयनीयम्। रात्रौ 4 वा 5 होरापर्यन्तं नैव शयनीयम्। न्यूनातिन्यूनं रात्रौ 7 वा 8 होरापर्यन्तं शयनीयं, येन आगामिनि दिने वयं सम्यक्तया शान्ततया च स्वीयं निर्धारितं कार्यम् अनुष्ठातुं शक्नुमः। भवद्भिः सहसा न किमपि विदधितव्यं वा निर्णेतव्यम्। भवद्भिश्च स्वीयाः भावाः नियन्त्रणीयाः सन्ति। मह्यं तु निद्रा नाम सर्वोत्तमा सुस्वास्थ्ययुक्तिः अस्ति। आगच्छन्तु अधुना अक्षयकुमारवर्यं शृणुमः। नमस्कारः, अहमस्मि अक्षयकुमारः। सर्वप्रथमं तु अहम् अस्माकम् आदरणीय प्रधानमन्त्रीवर्यस्य धन्यवादं करोमि, यतः तदीये मन की बात कार्यक्रमे अहमपि स्वकीय मनोगतस्य कथनाय अवसरं प्राप्तवान्। भवन्तः जानन्ति यत् अहं शारीरिकस्वास्थ्याय यावान् उत्साही अस्मि, ततोप्यधिकम् उत्साही प्राकृतिकरीत्या स्वास्थ्यरक्षणाय अस्मि। एताः चाकचिक्ययुताः अत्याधुनिकव्यायामशाला न मह्यं रोचन्ते। मह्यं तु बहिः तरणं, बैडमिण्टन् क्रीडा, सोपानारोहणं, मुद्गरेण व्यायामः, उत्तमः पौष्टिकाहारः इत्येतत् सर्वं रोचते। यथाहं विश्वसिमि तदनुसारं शुद्धघृतं यदि उचितमात्रायां खादामः तर्हि महान् लाभः भवति। परम् अहम् अवलोकयामि बहवः युवबालाः एतेन कारणेन घृतं न सेवन्ते, यतः ते चिन्तयन्ति यत् घृतेन ते स्थूलाः भविष्यन्ति इति। वस्तुतः एषः प्रबोधः अत्यावश्यकः अस्ति यत् किं किम् अस्माकं स्वास्थ्याय लाभकरं किं च हानिकरं भवति इति। चिकित्सकानां परामर्शेण भवन्तः स्वजीवनशैलीं परिवर्तयन्तु, न तु कस्यचित् चलच्चित्रनायकस्य शरीरं दृष्ट्वा। अभिनेतारः चलच्चित्रेषु यथा दृश्यन्ते बहुधा ते तथैव आकर्षकाः न भवन्ति। आकर्षणाय अनेक प्रकारकाणि विशेषवस्त्राणि अथ च विशेषप्रविधेः प्रयोगः तत्र सम्पादने भवति। अथ च वयं तत्सर्वं दृष्ट्वा स्वशरीरे परिवर्तनं कर्तुम् अनुचितानाम् उपायानां प्रयोगं कुर्मः। अद्यत्वे बहवः जनाः स्टेरॉइड इत्यस्य प्रयोगं कृत्वा 6 पैक उत 8 पैक इति कथ्यमानाय वृकोदराय प्रवर्तन्ते। मित्राणि, एतादृशैः अनुचितमार्गैः शरीरं बहिर्भागात् अल्पसमयाय आकर्षकं जायते, परम् अन्तर्भागात् बलहीनं रिक्तं च जायते। भवन्तः सर्वदा स्मरन्तु, अवगच्छन्तु च, शॉर्टकट कैन कट योर लाइफ। शॉर्ट अर्थात अल्पश्रमयुतः मार्गः अस्माकं जीवनम् अल्पं कर्तुं शक्नोति। भवद्भिः अल्पकालाय नैव अपितु दीर्घकालिकं स्वास्थ्यम् अवाप्तव्यम्। मित्राणि, शारीरिकयोग्यता एकप्रकारेण तपस्या एव अस्ति। त्वरितं कॉफी पेय निर्माणम् अथवा निमेषद्वये नूडल्स निर्माणं नास्ति। एतस्मिन् नूतने वर्षे भवन्तः आत्मनि एव प्रतिज्ञां कुर्वन्तु यत् रसायनरहितं भोज्यम्, उचितं शारीरिकं योगम्, उत्तमं भोजनं, समयेन शयनं, किञ्चित् ध्यानम् अवश्यं कुर्मः। अथ च सर्वतः महत्त्वपूर्णं, यथा भवतां रूपमस्ति तम् आनन्देन स्वीकुर्वन्तु। अद्य प्रवृत्ति प्रदर्शनपरं परिशोधितं जीवनं न, वास्तविकं परिशुद्धं च जीवनं जीवन्तु। आत्मानं संरक्षन्तां, जयतु महाकालः। अस्मिन् क्षेत्रे अन्या अपि बहव्यः स्टार्टअप्स इति नवप्रवर्तिताः संस्थाः सन्ति इति कृत्वा मया चिन्तितं यत् एकेन युवजनेन नवप्रवर्तनस्थापकेन चर्चा कर्तव्या, यो हि अस्मिन् क्षेत्रे उत्कृष्टं कार्यं सम्पादयति। नमस्कारः, मम नाम ऋषभ मल्होत्रा अस्ति। अहं बेंगलुरु वास्तव्यः अस्मि। अहमेतत् ज्ञात्वा बहु प्रसन्नः अस्मि यत् मन की बात इत्यत्र शारीर सौष्ठवस्य चर्चा जायते। अहं स्वयमपि शारीर सौष्ठवक्षेत्रे अस्मि। तथा च अस्माकं बेंगलुरु नगरे
तगडारहो नामकं नवप्रवर्तनम् अप्यस्ति। अस्माकं नवप्रवर्तनं भारतस्य पारम्परिकव्यायामम् अग्रे आनेतुं सङ्घटितमस्ति। भारतीयपरम्परायाम् एकः आश्चर्यान्वितः अभ्यासः गदाव्यायामः अस्ति। अस्माकं च सम्पूर्णावधानं केवलं गदा मुद्गरव्यायामयोः एव अस्ति। एतद् ज्ञात्वा जनाः विस्मिताः जायन्ते यत् कथं भवन्तः सर्वं प्रशिक्षणं गदाद्वारा एव कर्तुं शक्नुवन्ति। अहमेतत् सूचयितुमिच्छामि यत् गदाव्यायामः सहस्रवर्षेभ्यः प्राचीनः अस्ति। भारते च अस्याभ्यासः सहस्रवर्षेभ्यः सम्पाद्यते। भवता अवश्यमेव एषः लघुबृहत्सु व्यायामक्षेत्रेषु दृष्टः भवेत्। वयं चैनम् आत्मीयेन नवप्रवर्तनेन आधुनिकरूपेण पुनः आनयामः। अस्माभिः सम्पूर्णे देशे बहुस्नेहः अवाप्तः, अतीवोत्तमा च प्रतिक्रिया अधिगता अस्ति। मन की बात माध्यमेन अहं वक्तुमिच्छामि यत् एतदतिरिक्तमपि भारते बहवः प्राचीनतमाः व्यायामाः स्वास्थ्यसौष्ठवसम्बद्धाः पद्धतयश्च सन्ति, येषाम् अङ्गीकरणम् अस्माभिः करणीयं। विश्वस्मै चापि एतत् प्रशिक्षणीयम्। अहं सौष्ठवजगतः अस्मि। अनेन भवद्भ्यः एकां युक्तिं दातुम् इच्छामि। गदाव्यायामेन भवन्तः आत्मनः सामर्थ्यं, शक्तिम्, आसनं, श्वाससन्तुलनं चापि परिष्कर्तुं शक्नुवन्ति। अतः गदाव्यायामं स्वीकुर्वन्तु, अग्रे च नयन्तु। जयतु भारतम्। सखायः सर्वैरपि स्वीयाः विचाराः प्रकाशिताः, परं सर्वेषां मन्त्रस्तु समानः एव अस्ति। स्वस्थाः भवन्तु, सुस्थाः भवन्तु चेति। 24,200 वर्षस्य आरम्भार्थं भवतः समक्षम् आत्मनः सौष्ठवापेक्षया महत्तरः सङ्कल्पः कः भवितुम् अर्हति। मम परिवारजनाः, कतिपयदिनपूर्वं काशीनगरे एकः प्रयोगः विहितः, यस्य विषये अहं मन की बात श्रोतॄन् अवश्यं वक्तुमिच्छामि। भवन्तः जानन्ति यत् काशी तमिल संगमम कार्यक्रमे भागं ग्रहीतुं तमिलनाडुतः सहस्रशो जनाः काशीं समागताः आसन्। अहं तैः साकं संवादं कर्तुम् आभासीय प्रज्ञायुतस्य उपकरणस्य भाषिणी इत्यस्य प्रथमवारं सार्वजनिकप्रयोगं कृतवान्। अहं मञ्चे हिंदी भाषायां सम्बोधनं कुर्वन्नासं, परं भाषिणी इति उपकरणेन मम सम्बोधनं तत्र उपस्थिताः तमिलनाडुजनाः तस्मिन्नेव समये तमिल भाषायां शृण्वन्ति स्म। काशी तमिल संगमम् इत्यत्र आगताः जनाः अनेन प्रयोगेण अतीव उत्साहिताः दृश्यन्ते स्म। तद्दीनं दूरं नास्ति यदा एकस्यां भाषायां क्रियमाणं सम्बोधनं जनसमूहेन वास्तविकसमये स्वीयभाषायां श्रुष्यते। एवमेव चलचित्रेष्वपि भविष्यति, यदा दर्शकाः प्रेक्षागृहेषु आभासीय प्रज्ञया युगपदेव अनुवादं श्रोष्यन्ति। भवन्तः कल्पयितुं शक्नुवन्ति यद् यावदेषः प्रविधिः अस्माकं विद्यालयेषु, चिकित्सालयेषु, न्यायालयेषु च व्यापकरूपेण प्रयुक्तः भविष्यति, तदा कियत् महत् परिवर्तनं भविष्यति। अहम् अद्यतनीं युवसन्ततिम् अध्यर्थयामि यदसौ हि युगपदेव अनुवादसम्बद्धेषु आभासीय प्रज्ञोपकरणेषु समधिकम् अन्वेषणं कुर्वन्तु, प्रविधिमेनं च पूर्णतः प्रामाणिकं कुर्वन्तु। मित्राणि, परिवर्तमाने समये अस्माभिः स्वीयानां भाषाणां रक्षणं, तासां संवर्धनं चापि करणीयमस्ति। अधुना अहं भवद्भ्यः झारखण्डस्य आदिवासी ग्रामविषये वक्तुमिच्छामि। अनेन ग्रामेण स्वीयेभ्यः बालेभ्यः मातृभाषायां शिक्षाप्रदानार्थम् अद्वितीयः उपक्रमः विहितः अस्ति। गढ़वा मण्डलस्य मंगलो ग्रामे बालेभ्यः कुडुखभाषायां शिक्षा उपपाद्यते। अस्य विद्यालयस्य नाम कार्तिक उराव आदिवासी कुडुख विद्यालयः अस्ति। अस्मिन् विद्यालये 300 मिताः आदिवासी बालाः पठन्ति। कुडुखः उराव आदिवासिनां मातृभाषा अस्ति। कुडुख भाषायाः स्वकीया लिपिः अपि अस्ति, या तोलंग सिकी नाम्ना ज्ञायते। एषा भाषा शनैः शनैः लुप्यमाना आसीत्, यस्याः संरक्षणार्थम् अनेन समुदायेन स्वीय मातृभाषायां बालकानां शिक्षणार्थं निर्णीतम्। अस्य विद्यालयस्य संस्थापकः अरविन्द उरावः कथयति यत् आदिवासी बालाः आङ्ग्लभाषायां कष्टम् अनुभवन्ति स्म, येनासौ ग्रामबालान् मातृभाषायां पाठयितुम् आरब्धवान्। यदा तस्य प्रयासानाम् उत्तमपरिणामाः दृष्टा तदा ग्रामजनाः अपि तेन सह युक्ताः सञ्जाताः। स्वभाषायाम् अध्ययनेन बालानाम् अधिगमगतिः अपि वर्धिता।
अस्माकं देशे भाषाकाठिन्येन बहवः बालकाः मध्यमार्गे अध्ययनं त्यजन्ति स्म। एतादृशीनां समस्यानां निवारणार्थं नूतनया राष्ट्रियशिक्षानीत्यापि साहाय्यं भवति। अस्माकं प्रयासः अस्ति यत् भाषा हि कस्यचिदपि बालस्य शिक्षायां प्रगतौ वा बाधिका न भवेदिति। सखायः, अस्माकं भारतभूमिः प्रत्येकं कालखण्डे देशस्य विलक्षणपुत्रीभिः गौरवेण पूरिता अस्ति। सावित्रीबाई फुलेवर्या, रानी वेलुनचियारः च देशस्य एतादृशी विभूतिद्वयं वर्तते। तयोः व्यक्तित्वं प्रकाशस्तम्भवत् अस्ति यत् प्रत्येकं युगे महिला शक्तिम् उन्नतिमार्गं दर्शयिष्यति एव। अद्यतः कतिपयदिवसानन्तरं जान्युआरी मासे 3 दिनाङ्के वयं सर्वे एतयोः जन्मजयन्तीम् आचरिष्यामः। सावित्रीबाई फुले वर्यायाः स्मरणमात्रेण सर्वप्रथमं शिक्षा प्रसार समाज परिष्कार क्षेत्रयोः तस्याः योगदानम् अस्माकं समक्षम् आगच्छति। असौ सर्वदेव स्त्रीणां वञ्चितानां च शिक्षायै प्रबलतया अध्यर्थयति स्म। सा हि स्वीयेन समयेन अग्रे आसीत्। तात्कालिकानां च दुष्प्रथानां विरोधे सर्वदा मुखरा अवर्तत। शिक्षया समाजस्य शक्तीकरणे तस्या गहन विश्वासः आसीत्। महात्मना फुलेवर्येण साकं मिलित्वा तया पुत्रीणां कृते अनेकाः विद्यालयाः आरब्धा। तस्याः कविताः जनेषु जागृतिवर्धिकाः आत्मविश्वासपूरकाश्च भवन्ति स्म। असौ सर्वदेव जनान् अध्यर्थयति स्म यत् ते आवश्यकताकाले परस्परं साहाय्यं कुर्वन्तु, प्रकृत्या च साकं सामञ्जस्यं स्थापयन्तु। सा कियती दयापूर्णा आसीदिति शब्दैः प्रस्तोतुं न शक्यते। यदा महाराष्ट्रे दुर्भिक्षः आपतितः तदा सावित्रीबाई महात्मा फुलेवर्यश्च अकिञ्चनानां साहाय्यार्थं स्वीयगृहद्वाराणि उद्घाटितवन्तौ। सामाजिकन्यायस्य एतादृशम् उदाहरणं दुर्लभतया दृश्यते। यदा तत्र व्याधिभयं प्रसृतमासीत् तदा तया जनसेवायाम् आत्मार्पणं विहितं। तस्मिन् काले सा स्वयमपि रोगग्रस्ता संजाता। मानवतां प्रति समर्पितं तस्याः जीवनम् अद्यापि अस्मान् सर्वान् प्रेरयति। सखायः, वैदेशिकं शासनं विरुद्ध्य संघर्षकर्तृषु देशस्य अनेकेषु महत्सु व्यक्तित्वेषु राज्ञ्याः वेलु नाचियार् वर्यायाः नाम अन्यतममस्ति। तमिलनाडोः मम भ्रातृभगिन्यश्च तां वीरामङ्गै रूपेण स्मरन्ति, यस्यार्थः वीरा स्त्रीः इत्यस्ति। राज्ञी वेलु नाचियारः यादृशेन शौर्येण आङ्ग्लानां विरुद्ध्य युद्धं कृतवती, यच्च शूरत्वं तया प्रदर्शितं तत् अतीव प्रेरणास्पदम् अस्ति। आङ्ग्लैः शिवगङ्गा साम्राज्ये कृते सत्याक्रमणे तस्याः पतिः घातितः आसीत्, यो हि तत्रत्य शासकः अवर्तत। राज्ञी वेलु नाचियारः तस्याः पुत्री च कथञ्चित् शत्रुभ्यः पलायितवत्यौ। तदनन्तरम् असौ संघटनं निर्मातुम् आत्मनिष्ठसेनाधिकारिभ्यां मुरुदुभ्रातृभ्यां साकं च सेनानां सज्जीकरणे बहुवर्षपर्यन्तं सन्नद्धा अवर्तत। तया पूर्णसज्जतया आङ्ग्लानां विरुद्धं युद्धमारब्धं। महता साहसेन संकल्पशक्त्या च युद्धं कृतवती। राज्ञी वेलु नाचियार् वर्यायाः नाम तेषु सम्मिलितं भवति यैः आत्मनः सेनासु प्रथमवारं महिला समूहः संघटितः आसीत्। अहमेतं वीराङ्गनाद्वयं श्रद्धासुमनांसि समर्पयामि। मम परिवारजनाः, गुजरातराज्ये डायरा परम्परा प्रचलति। रात्रौ सहस्रशः जनाः डायरा मध्ये सम्मिलिताः भूत्वा मनोरञ्जनेन साकं ज्ञानार्जनं च कुर्वन्ति। अस्मिन् डायरा मध्ये सम्मिलिताः भूत्वा मनोरञ्जनेन साकं ज्ञानार्जनं च कुर्वन्ति। अस्मिन् डायरा क्रमे लोकसङ्गीतस्य, लोकसाहित्यस्य, हास्यस्य च त्रिवेणी सर्वेषां मनांसि आनन्देन पूरयति। अस्याः डायरा परम्परायाः एकः प्रसिद्धः कलाकारः भाई जगदीश त्रिवेदी वर्यः अस्ति। हास्यकलाकारत्वेन भाई जगदीश त्रिवेदिना विगतेभ्यः 30 वर्षेभ्यः आत्मनः प्रभावः सन्धारितः अस्ति। सद्य एव अहं भाई जगदीश त्रिवेदिनः पत्रं प्राप्तवान्। सहैव च तेन आत्मनः पुस्तकमपि प्रेषितमस्ति। पुस्तकस्य नाम सोशल ऑडिट ऑफ सोशल सर्विस इत्यस्ति। एतत् अतीवाद्भुतं पुस्तकम्। अस्मिन् लेखः अस्ति। एतत् पुस्तकम् एकविधम् आयव्ययपत्रमस्ति। विगतेषु 6 वर्षेषु भाई जगदीश त्रिवेदिना केभ्यः कार्यक्रमेभ्यः कियान् आयः प्राप्तः, कुत्र च तस्य व्ययः सञ्जातः इत्यस्य सम्पूर्णं विवरणं पुस्तके अस्ति।
इदम् आयव्ययपत्रम् अद्वितीयमस्ति, यतोहि तेन स्वीयं सम्पूर्णम् अर्जनं प्रत्येकं रूप्यकं समाजस्य कृते विद्यालयानां, चिकित्सालयानां, पुस्तकालयानां, दिव्याङ्गजनसम्बद्धानां च संस्थानां माध्यमेन समाजसेवायां व्ययीकृतम्। अत्र सम्पूर्णानां 6 वर्षाणां लेखा अस्ति। यथा पुस्तके एकस्मिन् स्थाने लिखितमस्ति, 22,200तमे वर्षे असौ स्वीयेभ्यः कार्यक्रमेभ्यः 1,35,35,970,670 रूप्यकाणि अर्जितवान्। तथा चासौ विद्यालये, चिकित्सालये, पुस्तकालये च 1,35,35,970,670 रूप्यकाणि व्ययितवान्। सः एकमपि रूप्यकम् आत्मनः कृते न धारितवान्। वस्तुतः अस्यापि पृष्ठे एका रुचिकरा घटना अस्ति। एवम् अभवत् यद् एकदा भाई जगदीश त्रिवेदी अवदत् यत् 17,200तमे वर्षे यदा असौ 50 वर्षीयः भविष्यति तदा स्वीय कार्यक्रमेभ्यः प्राप्तम् अर्जनं गृहं न नेष्यति, अपितु समाजाय व्ययीकरिष्यति। 17,200वर्षतः सः विविधेषु सामाजिककार्येषु प्रायः पादोन-9 कोटि रूप्यकाणि व्ययितवान्। कोऽपि हास्यकलाकारः स्ववचनैः सर्वान् हसितुं विवशीकरोति, परमसौ अन्तर्जगति कियतीभिः संवेदनाभिः जीवति इति भाई जगदीश त्रिवेदी वर्यस्य जीवनेन ज्ञातुं शक्यते। असौ PhD उपाधित्रयमपि धारयति इति ज्ञात्वा भवन्तः आश्चर्यचकिताः भविष्यन्ति। तेन 75 पुस्तकानि लिखितानि, येषु अनेकानि पुरस्कृतानि सन्ति। असौ सामाजिककार्येभ्यः अनेकैः पुरस्कारैः सम्मानितः अप्यस्ति। अहं भाई जगदीश त्रिवेदिनः कृते तस्य सामाजिककार्येभ्यः अनेकशः शुभकामनाः व्याहरामि। मम परिवारजनाः, अयोध्यायां राममन्दिरस्य विषये सम्पूर्णदेशे उत्साहः उल्लासश्च वर्तते। जनाः आत्मनः भावान् विविधरूपेण प्रकाशयन्ति। भवद्भिः दृष्टं भवेत्, विगतदिनेषु श्रीरामयोध्या विषयेषु अनेकानि नवगीतानि, नूतनानि भजनानि च विरचितानि सन्ति। अनेके जना अभिनवानि काव्यानि अपि लिखन्ति। एतेषु स्थापिताः अनुभविनः कलाकाराः सन्ति, अपि च नवीनाः उदीयमानाः युवानः कलाकाराः अपि मनोरञ्जकभजनानां रचनां कृतवन्तः। मयापि अनेकानि गीतानि, भजनानि च आत्मनः सामाजिकमाध्यमेषु अग्रे सारितानि। इदं प्रतीयते यत् कला संसारः स्वकीयायाम् अद्वितीयशैल्याम् अस्मिन् ऐतिहासिकक्षणे सहभागी भवति। एकः विषयः मम मनसि आगच्छति यत् अपि वयं सर्वे एतादृशीनाम् अखिलानां रचनानां सहभागीकरणं केनापि सामान्येन हैशटैग इत्यनेन करवाम। मम अनुरोधः अस्ति यत् हैशटैग श्रीरामभजन इत्येतेन स्वीयाः रचनाः सामाजिकमाध्यमेषु सहभागी करवाम। एतत् संकलनं भावभक्त्योः एतादृशः प्रवाहः भविष्यति यस्मिन् सर्वे राममयाः भविष्यन्ति। मम प्रियाः देशवासिनः, अद्य मया सह मन की बात इत्यत्र एतावदेव। 24,200 केवलं कतिपयहोरादूरमस्ति। भारतस्य उपलब्धयाः प्रत्येकं भारतीयस्य उपलब्धयः सन्ति। अस्माभिः पंचप्राणाः मनसि निधाय भारतस्य विकासार्थं निरन्तरं कार्यं कर्तव्यम्। वयं यत्किमपि कार्यं कुर्मः, यत्किमपि निर्णयं कुर्मः, अस्माकं प्रथमः मानदण्डः भवितुमर्हति यद् एतेन देशः किं प्राप्स्यति, देशाय कः लाभः भविष्यति इति। राष्ट्रं प्रथमम् अस्मात् महत्तरः मन्त्रः नास्ति। एतस्य मन्त्रस्य अनुसरणं कृत्वा वयं भारतीयाः स्वदेशं विकसितं स्वावलम्बिनं च करिष्यामः। 24,200तमे वर्षे भवन्तः सर्वे सफलतायाः नूतनानि शिखराणि स्पृशन्तु। सर्वे स्वस्था भवन्तु, निरोगाः भवन्तु, सुखिनः भवन्तु च, एषैव मम प्रार्थना अस्ति। 24,200तमे वर्षे पुनः देशस्य जनानां नूतनानाम् उपलब्धीनां विषये चर्चां करिष्यामः। अनेके धन्यवादाः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।